नहीं नहीं अंदर रूम में है सर अंदर रूम में है सर भैया आगे हटिए ना आप लोग आगे। अरे गुरु जी के आगे से आप लोग जरा हट जाए। आपका आदेश हुआ आगे बाबू
श्रियकान्ताय कल्याणनिधनेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ अस्मे देवासो वपुषे चिकित्सदयमासिरादम्पती रामश्रुतः पुमान् पुत्रो राजते विन्ददेवस्वधनिष्ठे रमाले देवः आशीर्दाय दम्पती रामश्रुता वरिष्ठो राजस्वगताकुं समोगता याविदः संयुक्तं कुम्भ्यासहेते अयामन्नवदिव्यः कृतः सर्गर्देवीवर्यस्य गायादेवानः पुत्रानुदासो अस्याः सह गायर्यसोमस्य मानयिन्वायासरगौ सह कुम्भ्यात् आशीर्महोच्चमनभक्तयास्तवशं तदादुद्रवयनं समर्चनम् सञ्जयं ख्यात्ताय सहसाहमित्रं प्राणो अन्यानो अभवान् सहत्तान् आशिषमेवैतामाशात् श्रेयोर्महात्रे अन्ततो निषुभा चतुष्मद्वारे पक्षन्तः प्रतिष्ठितं पत्न्ये पूर्णमात्रे भवति अस्मिन् लोके प्रतिष्ठानीति अस्मिन्नेव लोके प्रतिष्ठामि वृषसेनाधिपरेव देवदन्नः वृषभादेश्वरेव देवदन्नः हरिशैलाधिपरेव देवदन्नः भगवान् वेङ्कटदेव देवदन्नः श्रीश्रीनिवासः परदेवदन्नः श्रीश्रीनिवासः परमहंसदन्नः श्रीश्रीनिवासः कुलदेवदन्नः श्रीश्रीनिवासः परमागदन्नः तत्राप्ये धान्यलक्ष्मीः करकमलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणालम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयतु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रीवक्षस्महायुष्यमानाद्यमावीता शोभामानं महीयते धान्यं धनं वशं बहो
ॐ स्वस्तिदावसस्पतरवृत्रः विद्रोवशी क्षेत्रभ्वरेतन स्वस्तिदा भयङ्करः विष्णुस्त्वां रक्षतु चक्रमोत्थं जनः पूर्वगं शक्तिर्दक्षिणमपरं करोतीति तन्दबोधस्ताद्वासुगिरन्दरेश्वरेस्त्राः विघ्नाधीशो प्रसादादिन्द्रोपया दुःखाद्यमो वरुणो विक्रमात् कुबेरोत्तक्षया श्रीसर्वाभ्यपूर्णाभ्यः सम्यक् सुमनः सर्वे रक्षन्तु। महद्भ्यो नमः स्वामिनः स्वस्ति मन्त्रार्थाः सत्याः सफलाः सन्विधि तत्र भवतः श्रीमन्तो महान्तो गृह्णन्तु। तथास्तु। सर्वदेवस्य भगवतो नारायणस्य श्रीपदय पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूरिनाथमेतस्य श्री श्रीनिवासस्वामिनः परिपूर्णानुग्रहेण अयं देशाधिपो राजा देवदेवस्य परिपूर्णानुग्रहेण अस्मिन् देशे स्थितानां सर्वेषां भक्तजनानां सर्वेषां सहकुटुम्बानां च क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं देवदेवस्य परिपूर्णानुग्रहेण अस्मिन् देशे स्थितानां सर्वेषां भक्तजनानां च व्याधि चोर दुर्भिक्ष अनावृष्टि अतिवृष्टि राज्यबाधादि सर्वोपद्रवशान्तिद्वारा अस्मिन् देशे स्थितानां सर्वेषां भक्तजनानां सर्वेषाम् आस्तिकजनानां सर्वेषां च सम्पूर्ण सहकारेण राजा राज्यसम्बन्धित राष्ट्रसम्बन्धित सर्वकार्यसानुकूलता सिद्धिद्वारा राष्ट्र उत्तरोत्तराभिवृद्धिर्भूयात् तत्र भवन्तः श्रीमन्तो महान्तो गृह्णन्तु। तथास्तु। एष वै सोमराजायो विजते प्राणिविक्षत्या दधति प्राणीविद्भागे इन्द्रो देवता इन्द्रप्रसादात् राज्याभिवर्धनमश्नुते तेन प्राणीर्दिशं जयति तं दक्षिणा परिवहन्ति दक्षिणविद्भागे धर्मराजो देवता धर्मराजप्रसादात् आयुष्याभिवर्धनमश्नुते तेन दक्षिणां दिशं जयति तं प्रत्युञ्चमावर्तयन्ति प्रतीतिविद्भागे वरुणो देवता वरुणप्रसादात् पुत्रपौत्राभिवर्धनमश्नुते तेन प्रतीतिर्दिशं जयति तमुदीतिष्ठतमुपावहरन्ति उदीतिविद्भागे कुबेरो देवता कुबेरप्रसादात् धनधान्याभिवर्धनमश्नुते तेनोदीतिर्दिशं जयति सर्वदिग्भागे ब्राह्मणो देवता ब्राह्मणप्रसादात् सकलसाम्राज्याभिवर्धनमश्नुते तेन सर्वान् दिशं जयति तासामेषा परा भवति तस्यैषा परा भवति तस्योत्तरा भूयसे शुभवसनाय शतमानं भवति जनाय पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति धान्यं धनं वसं बहुपुत्रलाभं तदसंवत्सरं दीर्घायुः। भैया एक फोटो खींचो, फोटो खींचना। अंदर Thank you.